नारायण अखिल गुरो भगवन्नमस्ते नारायणीयम् दशकम् इरुत्योन् मत्योत्पवे भुव इलावृदनाम् निवश्ये गौरीप्रदानवनिता च न मात्रबाजी शर्वेण मन्द्रनुदिभिः समुपास्यमानम् सङ्कर्षणात्मगमदीश्वर संश्रये त्वाम् भद्राश्वनामग इलावृतपूर्ववर्षे भद्रस्रवोभिः ऋषिभिः भिहि परिणूयमानम् कल्पान्दगूढनिगमो धरणप्रवीणम् द्यायामि देव हयसि शतनुम् भवन्दम् द्यायामि दक्षिणगदे हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिषेव्यमाणम् उत्तुङ्गशान्दवलाकृतिम् एकशुद्धज्ञानप्रदम् नर भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनिके दुमाले लीलाविशेषलितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापदि सुतै च निषेव्यमाणम् तस्याः प्रियाय दृतकामतनुम् भजे त्वाम् रम्ये हृदीचि घलु रम्यगनाम् निवशे तद्वशनादमनुवर्यसपर्यमाणम् भक्तैगवल्सलममसरहृत्सुबान्दम् मत्स्याकृदिम् भुवननादभजे भवन्तम् वर्षम् हिरण्मय समाह्वयमौत्तराघम् आसीनमद्रिधृदि कर्मण कामडाङ्गम् संसेवदे पितृगण प्रवरोर्यमायम् तुम् ताम् भगवन् परचिन्मयात्मन् कुरुषु प्रिययादरण्या संसेविदो महिद मन्द्रनुदि प्रभेदैः दंष्टाङ्ग्रकृष्टगणपृष्ट गरिष्ठवष्मा तुम्पाकिविज्ञनुद यज्ञवराखमूर्ते यां याम् दिशम् भजति किम्बुरुषाख्यवर्षे संसेविदो हनुमता दृढभक्तिभाजा सीताभिराम परमाल्बुदरूपशाली रामात्मग परिलसन् विष्णो श्रीनारदेन सह भारदगण्डमुख्यैः साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिह साधु जनाभिरक्षी नारायणो नरसः परिपाहि भूमन् प्लाक्षेकरूपमयि शाल्मल इन्दुरूपम् द्वीपे भजन्ति कुशनामनिवन्निरूपम् क्रौञ्जेम्बुरूपमदवायुमदम् च शाके त्वाम् ब्रह्मरूपमयि पुष्कर नाम् निलोका सर्वै ध्रुवादिबिरुडु प्रगरैर्ग्रहैश्च पुच्छादिकेष्वयवेष्व विकल्प्यमानैः त्वं शिंसुमारवबुषा महदामुपास्य सन्ध्यास्य रुन्दिनरकम् मम सिन्धुसायिन् पातालमूलभुवि शेषतनुम्बवन्दम् लोलैककुण्डलविराजिसहस्रशीर्षम् नीलाम्बरं द्रुतकलम् भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेखनाद नारायणा अखिल गुरो भगवन् हरे कृष्णा गुरुवायुरप्पा नारायण नारायण नारायण